कवयंवरो शङ्करः दुर्बुधाभ्योऽभयङ्गः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीभ्यां नमः शशीपुरन्द्राभ्यां नमः मातृपितृभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेव स्थानदेवताभ्यो नमः वस्तुदेवताभ्यो नमः शर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः सर्वविघ्न विनाशाय सर्वकल्याणाय पार्वतीपुत्राय श्रीगणेशाय नमो नमः मंगलमूर्तये नमः विघ्नविनाशाय नमः ततः संकल्पः Hello son, ka bhai? Hello son, person.